श्रीलक्ष्मीसहस्रनामस्तोत्रम्। नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्यमहामते। महालक्ष्म्या महादेव्याः भुक्तिमुक्त्यर्थसिद्धये। श्रीगार्ग्य उवाच। सनत्कुमारमासीनं द्वादशादित्यसन्निभम् अपृच्छन् योगिनो भक्त्या योगिनामर्थसिद्धये। सर्वलौकिककर्मभ्यो विमुक्तानां हिताय वै भुक्तिमुक्तिप्रदं जप्यम् अनुब्रूहि दयानिधे। सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः। आस्तिक्यसिद्धये नृणां क्षिप्रधर्मार्थसाधनम्। खिद्यन्ति मानवाः सर्वे धनाभावेन केवलम्। सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामना।